ओम आकुतं च स्वाहा ओम आदितं च स्वाहा ओम विज्ञातं च स्वाहा ओम आदितं च स्वाहा विज्ञातश्च स्वाहा चितश्च स्वाहा चितं च स्वाहा नाम च स्वाहा बृहस्पति पुरोहिता देवदेवानां स्वाहा बृहस्पति पुरोहिता देवदेवानां स्वाहा ओम पुत्रश्च स्वाहा दासस्य स्वाहा ओम पूर्णमासस्य स्वाहा बृहस्पति पुरोहिता देवदेवानां स्वाहा ओम ऋता स्वाणाऋता गन्धर्वस्य इदं ब्रह्मक्षत्रपातो तस्मै वटे स्वाहा तस्य अक्षभ्यो नामतेभ्यो वटे स्वाहा ओम सुषमा सूर्यो राशि चंद्रमा गन्धर्वस्य इदं ब्रह्मक्षत्रपातो तस्मै वटे स्वाहा ओम ऋषुपुत्रो ब्रह्मक्षत्रपातो तस्मै वटे स्वाहा तस्य नक्षत्राणि अक्षरेभ्यो वेदेभ्यो नामते वटे स्वाहा ओम भुजे सुपर्णो यज्ञो गन्धर्वस्य इदं ब्रह्मक्षत्रपातो तस्मै वटे स्वाहा ओम ब्रह्मा गन्धर्वः तस्य पातो बृहस्पति स्वाहा ओम नामतेभ्यो वटे स्वाहा ओम प्रजापति विश्वकर्मा मनो गन्धर्वः इदं ब्रह्मक्षत्रपातो तस्मै वटे स्वाहा ओम तस्य सामान्य इष्टेभ्यो नामते वटे ईशिरो वायभ्यो गन्धर्वः इदं ब्रह्मक्षत्रपातो तस्मै वटे तस्य ऊर्जो नाम ते वटे तो भुवनस्योपते च उपरीगीता विराटोपते अस्मै ब्राह्मणे क्षत्राहे मही शर्मा ये देवताभ्यः देवताभ्यो भोग यज्ञस्य राजस्व प्रेतानि पदि निर्यते सचेषि वादिवि दुर्गानि दासे स्वाहा। ये पानस पानस करिए महाराज। ओम परम मिडिल ओम परमात्मने पुरुषोत्तमाय पंचभूतात्मकाय मंत्रनाथाय आधार शक्ति समाल बंधम कुंदो नमः आधार शक्ति समाल बंधम कुंदो नमः अर्घो नमः तो पुष्पम नमः कलश पुष्पा अर्घो नमः तो पुष्पम नमः अर्घो नमः तो पुष्पम नमः अर्घो नमः तो पुष्पम नमः। धूपस्तरीय महाराज। ओम ओम शुभम करोति कल्याणम आरोग्यम सुख संपदां शस्त्रुबुद्धि विनाशाय दीप ज्योति नमोस्तुते नमः समाल बंधम कुंदो नमः अर्घो नमः तो पुष्पम नमः अर्घो नमः तो पुष्पम नमः अर्घो नमः तो पुष्पम नमः। धूपस्करी मात्र। ओम चंद्रमा मनसो जातक्षो सूर्यो जायते श्रोता द्वादश्य प्राणस्य मुखादिग्ने रजायते। ओम समालबंधम कुंदो नमः अर्घो नमः तो पुष्पम नमः अर्घो नमः तो पुष्पम नमः। श्री भगवान स्कर। ओम नमो धर्मनिधानाय नमः प्रत्यक्षाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय समालबंधम कुंदो नमः अर्घो नमः तो पुष्पम नमः अर्घो नमः तो पुष्पम नमः। ओम यत्रास्ति माता न पिता न बंधु भ्राता नो यति यत्र दिनं न रात्रि तद्वदीपं शरणं प्रपद्ये आत्मने नारायण आधार शक्ति धूपदीप संकल्पानस्तु धूपो नमः तो दीपो नमः। ओम तत्सत् ब्रह्म अद्य तावतिथौ माघमासस्य शुक्लपक्षे पुण्यमती महापर्वणि चतुर्थी व्रतं पंचम्यायां शनिवाराय शनामितं महागणपते कुमाराय श्री सरस्वती प्रजापते विश्वकर्मणे द्वारदेवताभ्यो दुर्गायत्र्यं वरुणाय पुरुषाय देवताभ्यो भवाय देवाय सर्वाय देवाय रुद्रादेवाय पशुदेवाय भीमादेवाय महादेवाय पार्वती सीता परमेश्वराय ओम नमः राकाय नमः श्रीनिवासाय नमः कोय नमः धात्रे नमः अन ऐश्वर्य नमः हर ऐश्वर्य नमः एकांत वासन्ने नमः। क्या नाम है बेटे का जिसका मेरा है? वीरेन सुमली सुतस्य श्रीमान विमल सुमली गोद शामिल चे मोजी बंधन निमित्तकम देवताभ्यो धूप दीप संकल्पानस्तु धूपो नमः तदीपो नमः धूपो नमः तदीपो नमः। मैं दोबारा फिर देखूंगा। इधर से इधर भेजी यहाँ पर आजा ये भेजी इधर से ये माता के फोटो के सामने ऐसे ही खड़े हो जाओ वहाँ सीरियल से जैसे खड़े हो बराबर। डालो डाल डाल दिया। माता से प्रार्थना करो, दे रहे हैं माता को सद्बुद्धि दे, विद्यावान बने वो, सरस्वती वान बने वो, खानदान का नाम रोशन करे। ये ना सात देवियों वाला नहीं, आप उधर ही डालो माता के, हो गया सबको। शाम सुंदरी निर्गुण निष्क्रिय नित्य सचिदानंद रूपिणी नमोस्तुते महार भाई मां शरणागता ज्वालामुखी माझाले जाला पिंगलोचनी जालते जय महती जय ज्वालामुखी नमस्ते मां शारदा वरदा देवी मोक्षदाता सरस्वती नमस्तस्तै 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 नमो नमः। ओम शर्मंगलमांगल्ये शिव शर्वर्षादे अनुमति नमः। उठाओ। नाकाय नमः, शनिवाले नमः, ओहे नमः, दात्रे नमः, ऐश्वर्ये नमः, सर्व ऐश्वर्ये नमः। समाल बंधम कुंदूर ऊपर वाले पहले वाले अनुमति समाल बंधम कुंदो नमः, राकाय समाल बंधम कुंदो नमः, शनि वाले समाल बंधम कुंदो नमः, कोहे समाल बंधम कुंदो नमः, दात्रे समाल बंधम कुंदो नमः, सर्व ऐश्वर्य समाल बंधम कुंदो नमः, अन ऐश्वर्य समाल बंधम कुंदो नमः। समाल बंधम कुंदो नमः, अर्घो नमः तो पुष्पम नमः, अनुमति अर्घो नमः तो पुष्पम नमः, राकाय अर्घो नमः तो पुष्पम नमः, शनि वाले अर्घो नमः तो पुष्पम नमः, कोहे अर्घो नमः तो पुष्पम नमः, दात्रे अर्घो नमः तो पुष्पम नमः, अन ऐश्वर्य अर्घो नमः तो पुष्पम नमः। ओम सर्व ऐश्वर्य अर्घो नमः तो पुष्पम नमः, अर्घो नमः तो पुष्पम नमः। 300 के 710। प्रिया कांता कामिनी पद्मोचनी प्रहलादनी महामाता दुर्गा महाराजनी पायमां शरणागतां जलमुखी माझाले जाला पिंगलोचनी जाते जय माते जय जलमुखी नमस्तुते माता दादे मोक्षदाता सरस्वती नमस्तस्यै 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 नमो नमः। परम पर नमस्कार। उमाभ्याम जानुभ्याम पाणिभ्याम शिरसा उरसा वसा मनसा अष्टांग नमस्कारम। ओम हरि ओम महा स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो मजा आ रहा हूँ भगवान, मजा आ रहा हूँ। ओम पृथिव्यां पय ओषधीषु पयोधिवन्तरिक्षे पयोदाः पयस्वतिः प्रपदिश सन्तु मयि। दूध दही।